श्रीमहालक्ष्मीध्यानं या पद्मा पद्मा सा पद्मासनस्ता विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्थनभरणमिता शुभ्रवस्त्रोत्तरीया स्नापिता हेमकुम्भै नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिणीं सरसिजं वन्दे मुकुन्दप्रियाम् सहस्रदलपद्मस्य कर्णिकावासिनीं पराम् शरत्पावर्णकोटीन्दुप्रभाजुष्टकराम् वराम् स्वतेजसा प्रज्वलन्तीम् सुखदृश्याम् मनोहराम् प्रतप्तकाञ्चननिभाम् शोभाम् मूर्तिम् मतिं सतीम् रत्नभूषणभूषाढ्याम् शोभितां। पीतवासना ईषद्धास्य प्रसन्नास्याम् रम्यां सुस्थिरयौवनाम् सर्वसम्पत् धात्रीञ्च महालक्ष्मीं भजे शुभाम् ध्यानेनानेन ताम् ध्यात्वा चोपचारै सुसंयुतः ॐ श्रीमहालक्ष्मी नमः ध्यायामि हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीं जातवेदो ममावह सहस्रदल पद्मस्तां स्वस्थां च सुमनोहरां शांतां च श्रीहरे कांतां तां भजे जगतां प्रसूम